नमो नमः। आज हम लोग रेखा गणित के परिचय के बारे में अध्ययन करेंगे। रेखायाः गणितं रेखागणितम् इति कथ्यते। अस्य गणितस्य किं प्रयोजनं, केनोद्देश्येन अस्य प्रणयनं जातं, कस्मिन् देशे सर्वप्रथमः विकृत इत्यादि जिज्ञासाविषये अत्र किञ्चित् उच्यते। अस्य गणितस्य प्रयोगेन अंतरिक्षपिण्डविषयकमध्ययनं क्रियते। यद्यपि विस्तृतक्षेत्रमस्ति अस्य विषयस्य, येन भौतिकज्ञाने अपि अस्य अनिवार्यता विद्यते, तथापि खगोलीयाध्ययने तु अस्य अनिवार्यता सततमेव अनुभूयते। सम्प्रति समतल ज्यामितिः, प्लेन ज्योमेट्री, ठोस ज्यामितिः, सॉलिड ज्योमेट्री इति प्रकारद्वयेन अस्य अध्ययनं क्रियते, यत्र क्रमशः द्विबिम्बीय 2 डायमेंशनल, त्रिबिम्बीय 3 डायमेंशनल पदार्थाः आगच्छन्ति। कालक्रमानुसारं सर्वप्रथमं भारतीय संस्कृते चरमोत्कर्षस्य समये अस्य रेखागणितस्य आरम्भो दरीदृश्यते। रेखागणितस्य सम्यक् विवेचनं प्राप्यते शुल्बसूत्राणां निर्माणकाले 3000 ईस्वी पूर्व यथार्थ विभिन्न वेदिकानां कुण्डकानां निर्माणं सम्पाद्यते स्म। तस्मिन् एव काले विविधेषु यज्ञेषु कुण्डानां स्वरूपे विविधता आसीत्। कुण्डप्रकारेषु वर्गस्य, समचतुर्भुजस्य, समभुजसवलम्बकस्य, आयतस्य, समकोण त्रिभुजस्य च प्रयोगाः भवन्ति। ग्रहज्ञाने गणितज्ञास्तु जानन्ति एव यत् परिलेखादिक्षेत्रनिर्माणे अस्य गणितस्य ज्ञानं नितराम् अनुभूयते। यूरोपदेशेषु रेखागणितस्य यत् प्रथमं पुस्तकं प्राप्यते तत्तु यूक्लिड् महोदयस्य एलिमेण्ट्स् इति आसीत्। कोणः रेखाद्वयस्य परस्परमेलनेन या आकृतिः निर्मिता भवति स एव कोणः। कोऽपि कोणः वर्णत्रयेणोच्चार्यते। तत्र कोणोत्पादकरेखयोः एकैको वर्णः कोणबिन्दौ च एकः तिष्ठति। प्रयोगार्थं कोणनिष्ठवर्णो मध्ये लिख्यते। कोण अब स, अत्र अब अकरेखायां अबिन्दौ सम्मेलनेन आकृतिः उत्पद्यते, तथा ब अक कोणः बोध्यते। समकोणः एका सरलरेखा अन्या सरलरेखा उपरि यत्र लम्बभूता पतिता भवति तत्र समकोणः उत्पद्यते। समाकोणोत्पादकरेखायाः उभौ पार्श्वौ समकोणौ भवतः। समकोणस्य मानं 90 अंशं भवति। एकं समकोणः बराबर 90 अंश डिग्री। अत्र एकस्यां सरलरेखायां द्विबिन्दौ तद्रेखायाः लम्बवत् पतिता भवति। अतः अत्र तत्र द्वौ कोणौ उत्पद्यते, स एव समकोणः भवति। तदप बराबर 90 अंशः। तदक
90 डिग्री 90 यो कोणः स अधिकोणः भवति। न्यूनकोणः 90 समकोणात् न्यूनकोणो भवति। कस्यापि पदार्थस्य प्रान्तः सीमा कथ्यते। एकाधिकया रेखया आवृतं धरातलं क्षेत्रं भवति। यत् क्षेत्रं नियतकेन्द्रबिन्दुतः समान्तराले कृतायाः परिधिरेखायाः अन्तर्गतं तत् क्षेत्रं वृत्तमिति कथ्यते। परिधि वृत्तस्य सीमान्तरेखा एका परिधि उच्यते। वृत्तस्य मध्ये स्थितं बिन्दुकेन्द्रं स्थित इति कथ्यते। उपरोक्त वृत्तक्षेत्रे केन्द्रं वर्तते। वृत्तस्य केन्द्रगता परिधिस्थस्य बिन्दुद्वयलग्ना रेखा व्यासरेखा भवति। इयं न्यासरेखा वृत्तस्य समानखण्डद्वयं करोति। वृत्तस्य केन्द्रात् परिधिपर्यन्तं सरलरेखा त्रिज्यारेखा भवति कथ्यते। त्रिज्यारेखैव व्यासार्धं रेखा अपि कथ्यते। उपर्युक्त क्षेत्रे क केन्द्रात् क रेखा अक रेखा वा परिधिपर्यन्तं गता, अतः सा त्रिज्यारेखा अस्ति। वृत्तस्य भागम् अर्धवृत्तं कथ्यते। वृत्तक्षेत्रं व्यासरेखा एवं अर्धं करोति। सरलरेखा भी आवृतं क्षेत्रं ऋजुभुज क्षेत्रं कथ्यते। रेखाश्च भुजरूपा भवन्ति। यत् क्षेत्रं तिस्रैभिः रेखाभिः निर्मितं तत् त्रिभुजमिति कथ्यते। चतुस्रैभिः रेखा आवृतं क्षेत्रं चतुर्भुजं कथ्यते। चतुस्रैभिः रेखाभिः अधिकं बहुभिः रेखाभिः आवृतं क्षेत्रं बहुभुज क्षेत्रं कथ्यते। पंचभिः रेखाभिः निर्मितं क्षेत्रं पंचभुजं, खड्भिः रेखाभिः निर्मितं क्षेत्रं खड्भुजं, सप्तभिः सप्तभुजमित्याद्यः बहुभुज क्षेत्रं कथ्यते। यस्त्रिभुजस्य त्रयो भुजा समानाः तत् समभुज त्रिभुजं कथ्यते।